हरि ओम्। नमः सर्वेभ्यः। अद्य एकादशमी कक्षार्थं सर्वेभ्यः स्वागतम्। Welcome you all for the 11th session on online Sanskrit classes. अद्यतनपाठात् पूर्वम् एकवारं ह्यस्तनकक्षायाः पुनस्मरणं कुर्मः। ह्यस्तनकक्षा आसीत् दशमीकक्षा। सो तस्य पुनस्मरणं वयं कृत्वा वयम् अद्यतनपाठं वयं पठामः। यः वयं भूतकालस्य प्रयोगं वयं दृष्टवन्तः। इत्युक्ते बालकः गच्छति, वर्तमानकालः, बालकः गतवान्, सीता गतवती, वैद्यः गतवान्, बालिका गतवती। अनन्तरं तेषां बहुवचनरूपाणि अपि अस्माभिः दृष्टानि। उदाहरणं रामाः गतवन्तः, सीताः गतवत्यः, वैद्याः गतवन्तः, बालिकाः गतवत्यः। अनन्तरं यदा अहम् इत्यस्य प्रयोगः भवति तत्र गतवान् गतवती एतयोः प्रयोगः अपि भवति। उदाहरणम् अहं गतवान्, अहं गतवती। अनन्तरं तथैव वयम् इत्यत्र अपि वयं गतवन्तः, वयं गतवत्यः एवं वयं दृष्टवन्तः। अनन्तरं यः भविष्यत्कालस्य विषये अपि वयं पठितवन्तः। उदाहरणं सर्वे एकवचनरूपाणि रूपेभ्यः उदाहरणं रामः गच्छति वर्तमानकालः, रामः गमिष्यति इति भविष्यत्कालः। अत्र गच्छति इत्यस्य भविष्यत्कालरूपमस्ति गमिष्यति। लिखति लेखिष्यति, मिलति मेलिष्यति एवं वयं दृष्टवन्तः। अनन्तरं रामः गमिष्यति, सीता गमिष्यति, यानं गमिष्यति एवं दृष्टवन्तः। अनन्तरं बहुवचने अपि रामाः गमिष्यन्ति, सीताः गमिष्यन्ति, यानानि गमिष्यन्ति। अत्र गमिष्यति गमिष्यन्ति एवं रूपाणि सिद्ध्यन्ते। अनन्तरं अहम् इत्यत्र अहं गमिष्यामि, अहं गच्छामि। अहं गच्छामि इति वर्तमानकालरूपम् अस्ति, अहं गमिष्यामि इति भविष्यत्कालरूपम् अस्ति। तथैव वयं गच्छामः इति वर्तमानरूपं, वयं गमिष्यामः इति भविष्यत्कालस्य रूपं। सो एवं वयं अभ्यासमपि वयं कृतवन्तः ह्यः भविष्यत्कालस्य विषये। यत् अस्मिन् विषये अद्यापि वयं किञ्चित् विस्तारेण दृष्ट्वा वयम् अग्रिमविषयं पठामः। अनन्तरं यदि तर्हि इत्यस्मिन् विषये अपि वयं पठितवन्तः। उदाहरणं यदि वृष्टिः अस्ति तर्हि छत्रं नयामि इति वयं दृष्टवन्तः उदाहरणम्। अनन्तरं यदि परीक्षा अस्ति तर्हि बालकः पठति, यदि भानुवासरः अस्ति तर्हि कार्यालयस्य विरामः भवति। एवं बहूनि उदाहरणानि अस्माभिः दृष्टानि। अनन्तरं वयम् एतस्य अभ्यासमपि वयं कृतवन्तः। अनन्तरं च अपि इति एव एते चत्वारः शब्दाः अस्माभिः दृष्टाः। उदाहरणं रामः, लक्ष्मणः, सीता च वनं गतवन्तः। तथैव माता देवालयं, कार्यालयं, देवालयं, वाटिकां च गतवती एवं उदाहरणानि दृष्टवन्तः वयम्। अनन्तरम् अपि इत्यत्र बालकः श्लोकम् अपि पठति। अनन्तरं बालकः अपि श्लोकं पठति एवं वयम् उदाहरणानि दृष्टवन्तः। अनन्तरम् इति वन्दे मातरम् इति सैनिकाः वदन्ति। अनन्तरं शीघ्रं गच्छतु इति पिता वदति, सम्यक् खादतु इति माता वदति। एतादृशानि उदाहरणानि अस्माभिः दृष्टानि। अनन्तरम् एव इत्यस्य उदाहरणानि अपि वयं दृष्टवन्तः। उदाहरणं बालकः श्लोकं पठति, बालकः श्लोकम् एव पठति। अनन्तरं बालकः एव श्लोकं पठति
एवं बहूनि उदाहरणानि वयं दृष्टवन्तः। अनन्तरम् अत्र तः पर्यन्तं तः पर्यन्तं यत्र कुत्र फ्रम् टिल् इति उपयोगं कुर्मः तत्र तः पर्यन्तम् एतस्य उपयोगं कर्तुं शक्नुमः। उदाहरणम् अहं 6 वादनतः 7 वादनपर्यन्तं योगासनं करोमि एवं कर्तुं शक्नुमः। अनन्तरं 8 वादनतः 9 वादनपर्यन्तं भोजनं करोमि, अल्पाहारं करोमि। अनन्तरं 9 वादनतः 10 वादनपर्यन्तं विद्यालयं गच्छामि। सो एवम् उदाहरणानि वयं दृष्टवन्तः। अनन्तरम् एते सर्वे विषयाः अपि अस्माकम् अभ्यासपुस्तके 140 पुटसङ्ख्यातः 140 पुटसङ्ख्यापर्यन्तं सन्ति। सो तावदेव अद्यतनपुनस्मरणम्। अनन्तरं भविष्यत्कालस्य विषये किञ्चित् चर्चां कृत्वा वयम् अग्रे गच्छामः। यः अस्माभिः दृष्टं रामः, वैद्यः, शुनकः, सः, एषः, कः, भवान्, एते सर्वे शब्दाः अपि पुल्लिङ्गशब्दाः। अनन्तरं सीता, बालिका, नदी, सा, एषा, का, भवति, एते सर्वे शब्दाः अपि स्त्रीलिङ्गशब्दाः। अनन्तरम् अत्र नपुंसकलिङ्गे यानं, मित्रं शब्दद्वयमस्ति। एते शब्दे अपि नपुंसकलिङ्गशब्दे एव। अत्र एते शब्दाः सर्वे अपि एकवचनरूपाणि। अत्र सर्वाणि रूपाणि अपि एकवचनरूपाणि। अत्र भविष्यत्काले यदि एकवचनरूपं भवति तस्य रूपं गमिष्यति इति भवति। उदाहरणं रामः गच्छति, रामा गोस्, and रामः गमिष्यति, रामा will go. तथैव वैद्यः गच्छति, वैद्य goes, and वैद्यः गमिष्यति, वैद्य will go. सीता गच्छति, सीता goes, and सीता गमिष्यति, सीता will go. तथैव यानं गच्छति, यानं गमिष्यति, the vehicle will go. सो एतानि उदाहरणानि वयं दृष्टवन्तः। अनन्तरं एतेषां बहुवचनरूपाणि अत्र अधः दत्तानि सन्ति। उदाहरणं रामः इत्यस्य बहुवचनं रामाः, वैद्यः वैद्याः, शुनकः शुनकाः, अनन्तरं सः ते, एषः एते, कः के। तथैव स्त्रीलिङ्गे अपि सीता सीताः, सा ताः, बालिका बालिकाः, एषा एताः, नदी नद्यः, का काः, भवती भवत्यः। तथैव यानं यानानि, मित्रं मित्राणि। सो एतानि सर्वाणि रूपाणि अपि बहुवचनरूपाणि। अत्रापि भविष्यत्कालरूपम् अस्ति गमिष्यन्ति। अत्र वर्तमानकाले इन् द प्रेसेण्ट् टेन्स् वी विल् से रामाः गच्छन्ति, भविष्यत्काले रामाः गमिष्यन्ति। रामाः गच्छन्ति प्रेसेण्ट् टेन्स् फार्म्, all ramas are going. रामाः गमिष्यन्ति, all ramas will go. तथैव सीताः गच्छन्ति, all सीतास् are going. सीताः गमिष्यन्ति, all सीतास् will go. यानानि गच्छन्ति, vehicles are going. यानानि गमिष्यन्ति, vehicles will go. तथैव अत्र अहम् इत्यत्र भविष्यत्कालरूपम् अस्ति गमिष्यामि, अहं गमिष्यामि, अहं श्वः देवालयं गमिष्यामि, अहं श्वः मन्दिरं गमिष्यामि, अहं श्वः पत्रं लेखिष्यामि। एवं उदाहरणानि भवन्ति। अनन्तरम् अत्र वयम् इत्यत्र अपि गमिष्यामः इति प्रयोगः भवति। वयं श्वः देवालयं गमिष्यामः, we will go to temple tomorrow. वयं श्वः मन्दिरं गमिष्यामः, वयं श्वः वाटिकां गमिष्यामः, we will go to garden tomorrow. सो तावदेव वयम् अस्माभिः दृष्टानि। अस्तु, अद्यतन अग्रिमविषयः अस्ति
आरभ्य आरभ्य इत्यस्य आङ्ग्ल अर्थः अस्ति स्टार्टिङ्ग् फ्रम् इति। अत्र उदाहरणद्वारा वयम् अवगच्छामः। अत्र अद्य आरभ्य अहं संस्कृतं पठामि। I read Sanskritam from starting from today. So अद्य आरभ्य। So यत्र अद्य, श्वः, परश्वः, प्रपरश्वः, ह्यः, परह्यः, प्रपरह्यः एवं भवति, तत्र तः इति न भवति। अद्यतः अहं संस्कृतं पठामि इति न वदामः। अद्य आरभ्य अहं संस्कृतं पठामि, श्वः आरभ्य अहं देवालयं गच्छामि अथवा देवालयं गमिष्यामि, ह्यः आरभ्य अहं योगासनं करोमि एवं वक्तुं शक्नुमः। अत्र उदाहरणानि वयं पश्यामः। श्वः आरभ्य बालकः विद्यालयं गमिष्यति। बालकः विद्यालयं गमिष्यति। बाय् विल् गो टु स्कूल्। तथैव अत्र श्वः बालकः विद्यालयं गमिष्यति। टुमारो बाय् विल् गो टु स्कूल्। तथैव श्वः आरभ्य विद्यालयं गमिष्यति। स्टार्टिङ्ग् फ्रम् टुमारो बाय् विल् गो टु स्कूल्। इत्युक्ते पूर्वं बालकः विद्यालयं न गतवान्, अद्य अपि न गच्छति, श्वः आरभ्य एव बालकः विद्यालयं गमिष्यति इति अर्थः। So he didn't go yesterday, or he didn't go before now, or he is not going right now, he will start going from tomorrow. अतः श्वः आरभ्य बालकः विद्यालयं गमिष्यति। अग्रिम उदाहरणमस्ति। ह्यः आरभ्य विद्यालयस्य विरामः अस्ति। विद्यालयस्य विरामः अस्ति। The school holidays are there. And ह्यः विद्यालयस्य विरामः, ह्यः आरभ्य विद्यालयस्य विरामः अस्ति। Starting from yesterday, the school holidays are there. That means still school holidays are going on, but holidays started from yesterday. So आरभ्य सामान्यतया यदा कालवाचकशब्दाः भवति तत्र आरभ्य इत्यस्य प्रयोगः भवति। Wherever we wanted to say or specify the time related words like adya, shvaha, yaha, then we can use आरभ्य। तथैव जनवरी प्रथमदिनाङ्कात् आरभ्य संस्कृतकक्षा भविष्यति। So we can say even like that. So that's all with आरभ्य। कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। अत्र अग्रिमविषयः यदा तदा। आङ्ग्लभाषया when then इति वक्तुं शक्नुमः। अत्र उदाहरणैः वयम् अवगच्छामः। यानं मम नगरम् आगमिष्यति। क्षम्यतां, भवान् मम नगरम् आगमिष्यति। You will come to my town. भवान् मम गृहम् आगच्छतु। You come to my home. So there are two sentences, वाक्यद्वयम् अस्ति। अत्र यदा भवान् मम नगरम् आगमिष्यति तदा भवान् मम गृहं नयतु, आगच्छतु। When you come to my town, then you come to my home. So यदा भवान् मम नगरम् आगमिष्यति तदा भवान् मम गृहम् आगच्छतु। When you come to my town, then you come to my home. Basically मम गृहमपि आगच्छतु इति वक्तुं शक्नुमः। अग्रिम उदाहरणं, वयं काश्मीरं गतवन्तः। We went to Kashmir and तत्र बहु शैत्यम् आसीत्। There was more cold. यदा वयं काश्मीरं गतवन्तः तदा तत्र बहु शैत्यम् आसीत्। When we went to Kashmir, then there was more cold. So here basically yada tada is to compare the time when this particular action is happening. The another action was also there. Like when we were visiting Kashmir, the cold was there. And similarly, aham bhavatah griham agatavan, bhavan bhavatah grihe na asit. Aham bhavatah griham agatavan, I came to your house. And bhavan bhavatah grihe na asit, you are not there at your house.
अत्र यदा अहं भवतः गृहम् आगतवान्, when I came to your house, तदा भवान् भवतः गृहे न आसीत्. That time you are not there at your home. तथैव अहं बालकः आसम्, अहं संस्कृतं पठितवान्. अहं बालकः आसम्, I was a बालक. अहं संस्कृतं पठितवान्, I read संस्कृतम्. अत्र यदा अहं बालकः आसम् तदा अहं संस्कृतं पठितवान्. When I was kid, when I was child, then I studied संस्कृतं. यदा अहं बालकः आसम् तदा अहं संस्कृतं पठितवान्. तथैव अन्तिम उदाहरणम् अस्ति. 9 भविष्यति, संस्कृतकक्षा भविष्यति. 9 भविष्यति, 9 o'clock will come and Sanskrit kaksha bhavishyati, Sanskrit class will be there. Yada 9 bhavishyati tada Sanskrit kaksha bhavishyati. When there is a 9 o'clock, then there will be a Sanskrit class. So here yada tada will be used to specify the link between two sentences with respect to time. So any questions on this before we get started with the next one? अग्रिमविषयः अस्ति संख्यासु लिङ्गभेदः. There are genders in the numbers. So वयं पश्यामः, पूर्वमेव वयं जानीमः संख्याः. We already know the numbers. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. अत्र संख्याम् उपयुज्य अपि वाक्यरचनं कर्तुं वयं शक्नुमः. यथा 5 बालकाः सन्ति, उदाहरणं 5 बालकाः सन्ति, 5 बालिकाः सन्ति, 5 पुस्तकानि सन्ति. तथैव 6 बालकाः सन्ति, 6 बालिकाः सन्ति, 6 पुस्तकानि सन्ति. 7 बालकाः सन्ति, 7 बालिकाः सन्ति, 7 पुस्तकानि सन्ति. अनन्तरं 8 बालकाः सन्ति, 8 बालिकाः सन्ति. अत्र सन्ति एव नास्ति, 8 बालिकाः गच्छन्ति, 5 पुस्तकानि, 8 पुस्तकानि सन्ति. अस्य एवं वयम् उदाहरणानि दृष्टवन्तः. अत्र 5 आरभ्य 5, 6, 7 तत्र लिङ्गभेदः नास्ति. 5 बालकाः, 5 बालिकाः, 5 पुस्तकानि. अत्र 5 इति तत्र भेदः नास्ति. So there is no difference in the pancha when we use with different genders. Like pancha balakaha, we use pancha only for balakaha, balikaha, pustakani. Parantu atra एताः 4 संख्याः सन्ति खलु, अत्र लिङ्गभेदः अस्ति. So there is a gender difference when we use these 4 numbers. There is a gender difference. We cannot use 4 balakaah, 4 balikaah, 4 pustakani. We cannot use. So there is a little change happens in the number based on the gender. So वयं पश्यामः कीदृश परिवर्तनं भवति इति. अत्र उदाहरणमस्ति. एकम् इत्यस्याः संख्याः परिवर्तनमस्ति. एकः बालकः, एकः इति पुल्लिङ्गशब्दः. एकः बालकः, एका बालिका, एकं पुस्तकम्. अत्र एकः बालकः, एकः वृक्षः, एकः ग्रामः, एकः देवालयः, एकः विद्यालयः एवं भवति. तथैव एका बालिका, एका महिला, एका नर्तकी, एका वाटिका, एका पाठशाला. एवं एका इति स्त्रीलिङ्ग शब्दः अस्ति. अनन्तरं नपुंसकलिङ्गे एकं पुस्तकम्, एकं द्वारम्, एकं गृहम्, एकं पुष्पम्, एवम् एकम् इति प्रयोगः भवति. अनन्तरं द्वे इत्यत्र द्वयम् इति वयं योजयामः सर्वत्र. बालकद्वयं, 2 boys, पुरुषद्वयं, 2 men,
and Vidyalaya Dvayam, to school, Devalaya Dvayam, to temple, and Vatika Shamitam, Marga Dvayam, to roads. Like that, we can use Dvayam as a suffix for all the Pulinga Shabdas, not only for Pulinga Shabdas, but also for all genders. Like example, Balika Dvayam, two girls, uh, Vatika Dvayam, two gardens, Shala Dvayam, two school, Patashalas, and Pustaka Dvayam, two books, Dwara Dvayam, two doors, Netra Dvayam, two eyes, Pushpa Dvayam, two flowers. So if you suffix with Dvayam, then we it means that it's a set of two. And for Trini, अत्र भेदः अस्ति. त्रयः बालकः बालकाः, त्रयः पुरुषाः, त्रयः देवालयाः, त्रयः ग्रामाः, त्रयः मार्गाः. एवं त्रयः इत्यस्य प्रयोगः भवति. स्त्रीलिङ्गे तिस्रः इति भवति. तिस्रः बालिकाः, तिस्रः महिलाः, तिस्रः शाटिकाः, तिस्रः शालाः. So wherever we encounter Strilinga words in number 3, we have to use tisraha. तथैव त्रीणि इत्युक्ते 3. त्रीणि पुस्तकानि, त्रीणि नेत्राणि, त्रीणि द्वाराणि, त्रीणि गृहाणि, त्रीणि पुष्पाणि. So like that, त्रीणि we can use with Napumsakalinga words. So here त्रयः, तिस्रः, त्रीणि. तथैव चत्वारि इत्यत्र चत्वारः बालकाः, 4 boys, चत्वारः पुरुषाः, 4 men, चत्वारः देवालयाः, 4 temples, चत्वारः विद्यालयाः, 4 schools, चत्वारः मार्गाः, 4 roads. तथैव स्त्रीलिङ्गे चतस्रः, चतस्रः बालिकाः, 4 girls, चतस्रः महिलाः, 4 ladies, चतस्रः शालाः, 4 schools, चतस्रः वाटिकाः, 4 gardens. In the neuter it will be चत्वारि पुस्तकानि, चत्वारि युतकानि, shirts, चत्वारि द्वाराणि, doors, चत्वारि गृहाणि, houses, and चत्वारि pushpani, 4 flowers. So like that, here चत्वारः, चतस्रः, चत्वारि एवं भवति. So just repetition here. For ekam it will be ekah, eka, ekam. For dve it will be always dvayam, dvayam, dvayam at the end. And for त्रीणि it will be त्रयः, तिस्रः, त्रीणि एवं भवति. चत्वारि, for चत्वारि it will be चत्वारः, चतस्रः, चत्वारि. अनन्तरं पञ्च आरभ्य तत्र भेदः नास्ति. पञ्च पञ्च पञ्च, षट् षट् षट्, सप्त सप्त सप्त. इवन् सहस्र बालकाः सन्ति, सहस्र बालिकाः सन्ति, सहस्र पुस्तकानि सन्ति, एवमेव भवति. So the next thing is, how do we use verbs with these forms? Example, एकः बालकः अस्ति, एका बालिका अस्ति, एका बालिका गच्छति, एका बालिका गायति, एकं पुस्तकम् अस्ति, एकं यानम् आगच्छति. So if you see here, gacchati, agacchati, gayati, asti, all these are singular forms. And similarly for 2 also, we can for first 2 sets, for this ekah, eka, ekam, anantaram dvayam, dvayam, dvayam. For these 2 sets we can use ekavachana rupams of kriya padams. Example, balaka dvayam asti, there are 2 boys. Balika dvayam asti, there are 2 girls. Pustaka dvayam asti, there are 2 books. Tathaiva vidyalaya dvayam asti, there are 2 schools. Purusha dvayam asti, there are 2 men. And marga dvayam asti, there are 2 roads.
And Tathaiva Balakadoyam Vidyalayam Gachati. So there are two boys goes to school. Tathaiva Balikadoyam Geetam Gayati. Atra Gayanti will not be there. We might say in English, if there is a two and above, it will be plural. But here, as we use Dwayam, it becomes singular. The reason is when we use Dwayam, it means a set of two. So here, a set is a singular. For example, Balaka Dwayam, a set of two boys. So a set of two boys, the complete set itself is a singular. So that is why Ekavachanam is valid here. So Balaka Dwayam Devalayam Gachati, Balika Dwayam Geetam Gayati, Pustaka Dwayam Asti. Anantaram atra त्रीणि आरभ्य त्रीणि चत्वारि पञ्च आरभ्य सर्वे संख्याः अपि बहुवचने भवति. त्रयः बालकाः सन्ति, तिस्रः बालिकाः गायन्ति, त्रीणि पुस्तकानि सन्ति, तथैव चत्वारः बालकाः गच्छन्ति, चतस्रः बालिकाः गायन्ति, चत्वारि पुस्तकानि सन्ति, तथैव पञ्च बालकाः पठन्ति, पञ्च बालिकाः नृत्यन्ति, पञ्च पुस्तकानि सन्ति. अत्र always नृत्यन्ति, गच्छन्ति, आगच्छन्ति, santi. So all these are the bahuvachana plural forms. So from third onwards we can use plural forms. For first two we have to use the ekavachana forms. So that is all for genders in the numbers. So any questions we can clarify, and we will try to do some exercises on this. So if you see these dvayam, trayam, chatushtam, panchakam, shashtakam, so all these are a set of 3, 4, 5. Whenever we use these numbers, it will be considered as singular. Balakas chatushtam asti, Balakas shatakam asti. So 100 boys are there. But we will not go into that level. Only for 2 we will use as dvayam. अत्र अग्रिमविषयः अस्ति तृतीया इति, इत्युक्ते आङ्ग्लभाषया इन्स्ट्रुमेण्टल् केस् इति वयं वदामः. वयम् उदाहरणेन वयम् एतस्य अवगमनं वयं प्राप्नुमः. अत्र उदाहरणमस्ति सः कार्यं करोति, he does the work. सः हस्तेन कार्यं करोति, he does work with his hands. तथा अनन्तरं बालकः पुस्तकानि नयति, boy carries the books. बालकः स्यूतेन पुस्तकानि नयति, boy carries books with bag. In the bag, through bag he is carrying the books. And सौचिकः सीवनयन्त्रेण वस्त्रं सीव्यति. सौचिकः वस्त्रं सीव्यति. Tailor stitches the cloth. सौचिकः सीवनयन्त्रेण वस्त्रं सीव्यति. She stitches the cloth using the tailoring machine. And balika chamasena madhuram khadati. Balika eats sweet with spoon. So here hastaha, syutaha, सीवनयन्त्रम, chamasah. So these 4 items are the they are all instruments to do a particular action. Like for doing some karyam karoti, here to do some work, the hands are the tools. And similarly for carrying the books, the bag is the tool. And similarly for stitching the cloth, the tailoring machine is the tool. And madhuram, for eating the sweet, the spoon is the tool. So here bag, hand, bag, the machine and spoon, they are all the tools to do particular action. So whenever we want to say some tools, then we have to use these forms. Like hastaha becomes astena, syutaha becomes syutena, sivana yantram becomes sivana yantrena, chamasaha becomes chamasena. And similarly, if the tool is feminine, the next example is mitram chashakena chayam pibati.
The friend drinks tea using a glass. So all these are the masculine and neuter words. For all masculine neuter words, we will suffix with ena to specify that thing is a tool. And second thing is, if it is the feminine words like dvichakrika, it becomes dvichakrikaya. Like example, Lata dvichakrikaya vidyalayam gachati. Lata vidyalayam gachati. Lata goes to school. Lata dvichakrikaya vidyalayam gachati. Lata goes to school with a two-wheeler. And similarly, Pita kunchikaya talam udgatayati. Father opens the door, opens the lock using the key. So here key is the tool. And in the previous example, she goes to school. For going, the two-wheeler is the tool. And next is sauchikaha kartarya vastram kartayati. So vastram kartayati, she cuts the he cuts the cloth using the scissor. So scissor is the tool. So for that we will be modifying the form like kartari becomes kartarya. And similarly, balakaha ankanya chitram likhati. Balakaha chitram likhati. Boy writes the picture. And balakaha ankanya chitram likhati. He writes picture with pencil. And these are the forms. If you see the all masculine and neuter forms, we'll suffix with ena to specify it is a tool. And similarly for feminine forms, we will suffix with ya to specify it is a tool. Like dvichakrikaya, kunchikaya, kartarya, ankanya evam bhavati. Atra kanichana udaharanani santi. Ramaha ramena, balakaha balakena, शिक्षकः शिक्षकेन, देवः देवेन, फलं फलेन, पुस्तकं पुस्तकेन, चित्रं चित्रेण, and saha will become tena, and bhavan becomes bhavata. So all these are either pulinga or napumsakalinga words. And similarly for strilinga, it will be sita sitaya, like divichakrika divichakrikaya. Similarly sita sitaya, mala malaya, patrika patrikaya, devi devya, lekhani lekhanya, nartaki nartakya, and sa becomes taya, and bhavati becomes bhavatya. So all these are feminine forms. And for aham, it will be maya. So we will see where we will use saha, tena, taya, bhavata, bhavatya, maya. These words where we will use that we will see little later. The certain examples are there. Example, aham hastena likami, aham dandena tadayami, aham mukhena vadami, aham divichakrikaya gachami, aham nasikaya jigrami, aham angulya darshayami. So these are the sample words. And similarly, little longer words like longer sentences we can frame using this, like saha jalena snanam karoti, he takes bath with water. And balaha chamasena kshiram pibati, he drinks milk using a spoon. And ramaha hastena chitram nayati, Rama carries picture using ants. Shrishaha penakena vastram kshalayati, Shrisha washes the clothes using the soap. And Sita khedena pustakam patati, Sita reads the book with sadness. So shall we do some if you have any questions, let us clarify, and also we'll try to frame certain few sentences using this. So wherever we have like example preeti or khedaha, santoshaha, dukkhaha, so wherever we say this kind of bhavas, we will be using these forms, like dukkhaha becomes dukkena, khedaha becomes khedena, santoshaha becomes santoshena, balakaha santoshena madhuram kadati.
बालकः दुःखेन पठति, सीता खेदेन पुस्तकं पठति, अनन्तरं प्रीति becomes प्रीत्या and कृपा becomes कृपया. So भवान् कृपया करोतु, you do it with कृपा. So that's a regular example we'll be using, कृपया, प्रीत्या, खेदेन. So all these forms we'll be using it. अत्र अग्रिमविषयः अस्ति सह विना इति. आङ्ग्लभाषया वित् वितौट् इति वदामः. अत्र रामः रावणेन सह युद्धं कृतवान्. रामः युद्धं कृतवान्. राम did the fight and रामः रावणेन सह युद्धं कृतवान्. Rama did fight with Ravana. And similarly, लक्ष्मणः रामेण सह वनं गतवान्. लक्ष्मणः वनं गतवान्. लक्ष्मण went to forest. रामेण सह with Rama. लक्ष्मणः रामेण सह वनं गतवान्. He went with Rama to forest. And अहं मित्रेण सह नाटकं पश्यामि. I watch नाटकं with friend. And similarly, माता पुत्र्या सह कार्यं करोति. Mother does the work with daughter. And similarly, jalena vina. So saha is with. And when we use saha, we have to use tritiya forms. Tritiya forms are nothing but the instrumental case forms. And for vina, vina means without. Jalena vina jeevanam katinam. Without water, life is difficult. And mitrena vina aham vidyalayam na gacchami. Without friend, I will not go to school. I am not going to school. And madhurena vina balakaha bhojanam na khadati. Without sweet, boy doesn't eat bhojanam. And similarly, mata putriya vina devalayam na gacchati. Mother, without daughter, she will not go to temple. So these are the certain few examples, like few words like saha and vina, where we use these tritiya forms like ravanena, ramena, mitrena, putriya. And similarly, jalena vina, mitrena vina, madhurena vina, putriya vina. So these are the few usages of saha and vina. अत्र इदानीं संक्षेपः, अद्यतनकक्षायाः संक्षेपः, द सम्मरी आफ् टुडे. अद्य वयम् अस्माभिः भविष्यत्कालस्य प्रयोगः दृष्टः. यदा बालकः गमिष्यति, बालिका गमिष्यति एवम्. अनन्तरम् आरभ्य इत्यस्य प्रयोगः अस्माभिः ज्ञातः. उदाहरणम्, अद्य आरभ्य संस्कृतं पठामि, श्वः आरभ्य देवालयं गच्छामि, एवं वयं दृष्टवन्तः. अनन्तरं यदा तदा, यदा वृष्टिः अस्ति तदा अहं छत्रं नयामि. यदा अहं काश्मीरं गतवान् तदा तत्र शैत्यम् आसीत्. एतादृशानि उदाहरणानि वयं दृष्टवन्तः. अनन्तरम् अत्र संख्यासु लिङ्गभेदः. अत्र एकः, एका, एकं, तथैव द्वयं, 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 त्रयः, तिस्रः, त्रीणि, चत्वारः, चतस्रः, चत्वारि. अनन्तरं पञ्च आरभ्य लिङ्गभेदः नास्ति इति वयं दृष्टवन्तः. अनन्तरं तृतीया विभक्ति अथवा तृतीया विभक्ति इत्युक्ते इन्स्ट्रुमेण्टल् केस् इति आङ्ग्लभाषया. तृतीया विभक्त्या कथं वाक्यरचनं भवति इति वयं दृष्टवन्तः. उदाहरणं, रामः रावणेन सह युद्धं करोति, अथवा बालकः चमसेन खादति, पिता स्यूतेन नयति. एवं वयं विभिन्न उदाहरणानि वयं दृष्टवन्तः. अनन्तरं सह विना इत्यस्य उपयोगः आङ्ग्लभाषया वित् वितौट् इति वयं वदामः. रामः रावणेन सह युद्धं करोति, बालकः मित्रेण सह गच्छति. अनन्तरं जलेन विना जीवनं कठिनं. एतादृश उदाहरणानि वयं दृष्टवन्तः. अनन्तरम् अत्र एते सर्वे विषयाः सन्ति. तेषां सर्वेषामपि अभ्यासाः
अस्मिन् अभ्यासपुस्तके पुटसङ्ख्याः 47तः 350 पर्यन्तम् अस्ति. So there are all these exercises you can find in the workbook from the page number 47 to 53. So that's all for the today's session. Astu धन्यवादः. वयम् अग्रिमकक्षायां वयं सर्वे मेलिष्यामः. Thank you all. Let us all meet again in the next class. Thank you.